दंडिने पृथिव्यां मृत्योः नरसंहारः प्रारम्भः जातः इति श्रुत्वा यमलोकः भयभीता भवति वा? कर्करोग अघात मध्यपि इदं किम्? एतावत् जना मृताः तथा च एतावत् मरिष्यन्ति। सुष्ठु वार्ता, इदं महाराजं प्रति निवेदयामि एव। महाराज विजय भव। वदतु चै, अत्र मम करणयो समीपे मा वदतु। महाराज जीराज, यमलोकाधिपति, नरकस्य अन्नदाता, पृथ्वी नर प्राणी संहारक, यमराजस्य आगमन भवे। दण्डयते चामुण्डे। संसर्गजन्य कोरोना रोगस्य भयेन यमदूतः अपि भयभीतः जातः तथा च जनानां प्राणहरणार्थं पृथ्वीतले गन्तुम् अनुत्सुकाः इति यमराजः अपि न ज्ञातम्। चामुण्डे, अद्य मम स्वागतार्थं केवलं द्वौ एव, कुत्र सन्ति सर्वे दूताः? यमराज विजयी भव, सर्वे तु निद्रामग्नः, प्रातः उत्थापयामि तेषां, किन्तु किन्तु इदं किं कारणमस्ति वा? चित्रगुप्तः, चित्रगुप्तः, एतत् किं प्रचलति? समयपालनम् आवश्यकम्। तर्हि महाराज, यहतः सर्वे यमदूताः श्वासकाशबलसेन पीडिता, यमसभायां तु भ्रमिष्टः इव अवर्तन सर्वे। किं यमराजः विजयी भव, यमराजः विजयी भव। चित्रगुप्तः, इदं किम् आगमनस्य कारणं किम्? यमदासी, किं समस्या अस्ति भवत्यो? महाराज, यः पृथ्वीतलतः आगतात् मम भर्तुः कथं विचित्र एव कृतम्। चामुण्डा, किं विचित्र विचित्र कथं? रात्रौ कासबलास व्याधिना पीडितः सः, तस्मिन् शरीरे ओदनं पाचयित्वा आगच्छामि महाराज। यमदासी, किं वदसि भवती? अर्थात् चत्वारधिकशतं ज्वरेण पीडितः सः। चित्रगुप्त, किम् इदम्? संजीवनी ददाति सर्वेषाम्? आम् ददामि, तर्हि उपयुक्ता नास्ति तसा बूटी। किम् चामुण्डे? महाराज, एवं वक्तुम् आगच्छामि अत्र, अद्यतः मम भर्ता अपि कार्यार्थं न आगच्छति। किम्? मम अपि, यम आवास संकुलतः कोऽपि न आगच्छति, चलाई। चित्रगुप्त, किं श्रुतं मया? महाराज, भवन्तं किमपि दर्शयामि, चलतु। महाराज पश्यतु। अति उत्तमं, चित्रगुप्तः, अस्माकं प्रतिमासस्य ध्येयं पूर्णं भविष्यति खलु? महाराज, पृथ्वीतले कः गमिष्यसि? यम् अस्मि अहम्, अहं स्वयमेव गच्छामि। चलतु। भवतां नाम किम्? अहं तु अत्रतः एव द्रक्ष्यामि, शीघ्रं गत्वा आगच्छ महाराज। चामुण्डे दण्डयते, चामुण्डे दण्डयते, नमः अरे, सर्वेषां गृहाणि किमर्थं पिदानम्? अरे, पृथ्वीतले यमराजः अवतीर्णः, तथापि गृहवासकारणतः सर्वत्र शान्तिमनुभूत्वा सः आश्चर्यचकितं भवति। तदा हा, वदतु वदतु। न न, अहम् अस्मि अत्र संरक्षणार्थ, कोऽपि समस्या नास्ति अत्र, एकोऽपि मनुष्यः वृथा भ्रमणं न करोति। तिष्ठद्वयनिमिषं, कालान्तरेण वदिष्यामि। भोहो, अत्र किं करिष्यसि त्वं? चामुण्डे, कथं वस्त्रं धारयसि? किं चामुण्डे? यमराज अस्मि अहम्। यमराज कः? यमराज, गृहं गच्छ। आगच्छ आगच्छ। अवरोधपट्टिका कुत्र अस्ति? मास्क कुत्र अस्ति? मास्क? यदि पुनः मास्क विना द्रक्ष्यामि तर्हि कारागृहे प्रेषयामि। ब्रह्मदेवः, पृथ्वीतलस्य नरसंहारस्य वार्ता चित्रगुप्तं पूर्णतया ज्ञातम्। यमो भ्रमणध्वनि करोतु। महाराजस्य दूरध्वनि, वदतु। चित्रगुप्तः, इदं किं प्रचलति पृथ्वीतले अधुना? सर्वेषां गृहाणि पिदानं, गृहद्वारमपि पिदानं, भ्रमणे अपि मर्यादा, भ्रमणार्थ कोऽपि बहिर्न दृश्यते। महाराज,
महाराज अहम् उक्तम खलु पृथ्वीतले मा गच्छतु लघु चलचित्र संदेशं प्रेषयामि। संसर्गजन्य कोरोना विषाणु पृथ्वीतले शीघ्रं प्रसारितम्। तर्हि यदि व्याधिमुक्तं भविष्यतम् एकैव मन्त्रः गृहे तिष्ठन्तु सुरक्षितं भवन्तु। किमर्थं न उक्तम्? वक्तुम् अवसरं ददाति किम्? चित्रगुप्तः उपरि शीघ्रम् आगमिष्यामि अहम्। चित्रगुप्तः तु अरे कस्त्वम्? अरे चामुण्डे कात्वम्? सोहम्येन सर्वे जना भयभीताः भवन्ति। यमनकेतु अहम् एव प्रेषयामि सर्वान्। किं त्वं प्रेषयसि? महाराजः पश्य, तौ हस्तमेलनं करिष्यावः, आलिङ्गनं करिष्यावः। तर्हि अथ प्रारम्भं सम्पूर्ण खेलः। किं तर्हि स्वयं करोना विषाणु रोग प्रसरणस्य प्रत्यक्षकं यमराजं दर्शयति। किं दर्शयसि माम्? कथम् एकश्च त्रिणि करोति स्वयं? महाराज सहस्राणि उपरि पञ्जीकरणार्थम् आगमिष्यति। वृथा जल्पं मा कुरु, दूरि गच्छ। अधुना तु त्वया सहैव आगच्छामि। अथ किम्? स्मरतु भवान् गृहद्वारं कः स्पृष्टम्? चतुश्चक्रिकायाने उपविश्य स्वचित्रं चित्रित्वान् आपणे सेवफलं प्रक्षालनं विना कः खादित्वान्? हस्तमेलनं कः कृत्वान्? जनसम्मर्दे मनुष्यस्य करणं कः लुण्ठित्वान्? तर्हि किं मया नैकवारं कृत्वान्? इदं कारणादेव अहं त्वया सह उपरि आगच्छामि अधुना। चित्रगुप्तः अहम् उपरि आगच्छन्। नियमानाम् उल्लङ्घनं कृत्वा यमदेवः कोरोनाग्रस्तं भूत्वा यमलोके प्रत्यागच्छ। कोरोना पॉजिटिव। चमुण्डे विध्वंसं दृष्ट्वा ब्रह्मदेवेन नूतनि नियमानि उद्घोषयति। महाराज आगच्छति भवान्, तथापि अन्तः प्रवेशं न कर्तुं शक्नोति। चमुण्डे चित्रगुप्तः अहं प्रवेशं न कर्तुं शक्नोमि। आम् महाराज, चलचित्र संदेशं प्रेषयामि, निरीक्षणं करोतु। नमो नमः, अस्माकं वाहिन्यां सर्वेषां स्वागतम्। यमनिवासी जनानां कृते आवश्यकी सूचना। विषाणुप्रसारणस्य भयेन ब्रह्मदेवः सर्वेषाम् आज्ञापयत् सर्वे गृहे एव तिष्ठन्तु, सामाजिकदूरी स्थापयन्तु, बहुवार हस्तौ प्रक्षालयन्तु। बहिरागतात् कोऽपि दृष्टं तर्हि यमप्रशासनं शीघ्रं सूचना ददातु। वार्तापत्रं समाप्तं, धन्यवादः। चित्रगुप्त ब्रह्मदेवस्य आज्ञा अस्ति, भवन्तम् एकान्तवासगृहे प्रेषयतु इति। चतुर्दशदिनानन्तरं मेलिष्यावः। चामुण्डा द्रक्ष्यामि अहं सर्वेषाम्। माते पिताश्री आगच्छति, पिताश्री आगच्छति। पिताश्री मिष्ठान्यम् आनयति वा? तिष्ठ अहम् आगच्छ। भोः तिष्ठ, अत्र कुत्र प्रवेशसि? शतवार उक्तम् अहम्। यदा पृथ्वीतले गच्छसि तदा विषाणु अवरोधपट्टिका नारय, विषाणुनाशकस्य उपयोगं कुरु, सामाजिक अन्तर स्थापय। किन्तु मम शृणोति किम्? अधुना तु ब्रह्मदेवस्य आज्ञा, बहिरागतात् कोऽपि गृहे प्रवेशं मा ददातु। चल गच्छ एकान्तवासगृहे गच्छ, तमापि नयतु भवता सह एकान्तवासगृहे। अवरोहतु अधा मम स्कन्धौ खेलसि, अवरोहतु। गच्छ तमापि नयतु एकान्तवासगृहे। अयि शृणु अहं स्वस्थः चामुण्डे। न यमसभायां न गृहे, यमराजः अधुना तु एकान्तवासकेन्द्रे एव निवसिष्यति। माता
ददाते पिताश्री आगच्छति खलु तरी किमर्थं प्रवेशं न ददाति निरर्थक जल्पं मा कुरु गणनां स्मरतां वृता खेलं खेलतः अवरोध पट्टिका धारयतां अन्यथा पित्रा सह एकांतवास गृहे प्रेषयामि तत्र न खेल न यमट्युग योग्यं कृतं माते योग्यं कृतं अस्तु अस्तु तव न शृणोति खलु चल भ्राता आवं खेलं खेलवः यदि मानवानां नरकयातनां ददाति यमराजः सर्वदा तर्हि अधुना स्वयमेव भीतः कास बलास व्याधिना पीडितः यमदूताः दृष्ट्वा यमराजः भयकंपितः करोना नाम महारोगेन ब्रह्मदेवः रोग प्रतिबंधस्य व्यवस्था शीघ्रं करोतु यमराजः प्रबन्धः तत्कृतं तथापि सामाजिक दूरीकरणस्य नियमपालनम् अवश्यमेव करणीयम्